झी 24 तास एक पाऊल पुढे। संस्कृते विषये वैविध्यम अवलंब्य अत्र परिचय कारयन्तु सिद्धास्मि। संस्कृत विषये जनमनस्सु अस्पष्टा कल्पना सन्ति। ता सुस्पष्टीकर्तु तथा च संस्कृतस्य वास्तविकं स्वरूपं व्याप्तिं च प्रकटीकर्तुम् अयम् उपक्रमः। सम्प्रति संस्कृते कवि प्रकारकाः भिन्न भिन्न विषयाः ग्रन्थेषु सन्ति इति अत्र सारांशेन प्रस्तौमि। अस्मिन् विश्वे आद्यतमा भाषा संस्कृत भाषा एव। दशसहस्रवर्षपूर्वं वेदभाषारूपेण लोकेषु प्रसृता इयं भाषा सम्प्रति आधुनिकभाषारूपेण अपि अभ्यासकैः स्वीकृता। भाषा इयं विविधविषयैः अलङ्कृता वर्तते। यस्मिन् यस्मिन् सूर्यकिरणाः पतन्ति सः प्रत्येकं विषयः संस्कृतभाषायां वर्णितः वा शास्त्ररूपेण स्थापितः अस्ति। विविधधर्मशास्त्राणि, विज्ञानशास्त्राणि, मानव्यशास्त्राणि, ललितकलाशास्त्राणि, युद्धकलाशास्त्रं, शरीरविज्ञानशास्त्रं, योगशास्त्रं, कृषिशास्त्रं, वास्तुशास्त्रं, जलशास्त्रं, ऋतुशास्त्रं, वनस्पतिशास्त्रम् इत्यादयः सहस्रशः विषयाः संस्कृतग्रन्थेषु शास्त्ररूपेण वर्णिताः सन्ति। संस्कृतभाषा अखिले जगति प्राचीनतमा भाषा वर्तते। न केवल इयं प्राचीनतमा अपितु आधुनिकतमा अपि भाषा अस्ति। सरला, सुबोधा, सुगमा, गेया इयं भाषा तथा वैज्ञानिकी भाषा इयं। संस्कृत भाषा केवलं धर्मादिकार्यार्थम् उपयुज्यते इत्ययं महान् दुष्प्रचारः भ्रमश्च। चरक, वाग्भट, वराहमिहिर, सुश्रुत, आर्यभट आदिभिः असंख्यैः वैज्ञानिकैः पुरुषैः नैकानां विज्ञानशास्त्रग्रन्थानां संस्कृते रचनाः कृताः सन्ति। सहस्रशः संस्कृतग्रन्थाः हस्तलिखितरूपेण भारतवर्षस्य भिन्न भिन्न ग्रन्थालयेषु तथा लण्डन् स्थित ब्रिटिश म्यूजियम मध्ये अद्यापि अभ्यासकैः अस्पृष्टाः अनभ्यस्ताः तिष्ठन्ति। यदा इयं पूर्णा ग्रन्थसम्पद् लोकार्पिता भवेत् तदा संस्कृतभाषायाः वैश्विकं शास्त्रीयम् ऐश्वर्यं पूर्णरूपेण विलसिष्यति। बहुविषयधारिणी वर्तते। अत्र ललित साहित्यं वर्तते, यत्र गद्यपद्यकाव्यं, नाटक चम्पूकाव्यं वर्तते। अर्थशास्त्रं, राज्यशास्त्रं, न्यायशास्त्रम् एतादृशाः विज्ञानविषयाः, एतादृशाः मानवीयविषयाः सन्ति। अतः इयं भाषा ललितसाहित्यस्य भाषा, शास्त्राणां भाषा, विज्ञानस्य भाषा, धर्मस्य भाषा, दैनिकव्यवहारस्य भाषा अस्ति। तथा इयं भारतीयभाषाणाम् आधाररूपिणी जननी वर्तते। सम्प्रति संस्कृतज्ञानभाण्डारस्य यत् वैश्विकं स्वरूपं तत् सर्वासां विश्वभाषाणां तुलनया सर्वाधिकं वर्तते इति अभिमानविषयः खलु। मोक्षशास्त्राणि, अध्यात्मशास्त्राणि, विमानशास्त्रं, भाषाशास्त्रं, शिल्पशास्त्रं, आतोद्यशास्त्रं, गन्धशास्त्रम्, आहारशास्त्रं, वृक्षशास्त्रम्, अरण्यशास्त्रम् इति एतादृशाः विषयास्तु भाषासौन्दर्यं वर्धयन्ति। यादृशं विषयवैविध्यं संस्कृतभाषायां वर्तते तादृशं ज्ञानभाण्डारं जगति अन्यभाषासु नास्ति इति महत्त्वपूर्णं खलु। जयतु संस्कृतं, लसतु संस्कृतम्। झी 24 तास कृते कॅमेरामन रत्नशीलेन सह अखिलेश हळवे, ब्युरो रिपोर्ट। झी 24 तास एक पाऊल पुढे।